ओम हरि ओम श्री गुरुभ्यो नमः हरि ओम ओम श्री कृष्ण परमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्थायाः श्री आत्मसंयमयोगः श्री भगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः ततन्याति च योगी च न निरग्नितयः यं तं यातमिति प्राहुः लोकं तं विद्धि पाण्डव न तन्यत्तत्कल्पः योगी भवति कश्चन आरुरुक्षोर्मने योगं कर्मकारणमुच्यते योगारुरक्ततैव तमकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मतनुतच्यते तैव तन्कल्पतन्याति योगारुरक्तोच्यते उत्तरेतात्मात्मानम् आत्मानमतायेत् आत्मे नरत्म आत्मैवयात्मनो आत्मैनरत्नो बन्धु आत्मैनरत्मनः बन्धु आत्मानमनतच्च मैरनचितः अनत्तुतच्चुत्रे तेतात्मैव तत्तत् मना ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे ओम श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगः षष्ठोऽध्यायः ओम हरि ओम श्री गुरुभ्यो नमः हरि ओम सर्वधर्माननित्यश्च मामेकं शरणं व्रज अहं सर्वपापेभ्यः मोक्षयिष्यामि अच्युतः श्रीकृष्णार्पणमस्तु. श्रीकृष्णार्पणमस्तु. Thank you.